पुण्यक्षेत्रे मासानां मासे चैत्रमासे शुक्लपक्षे पूर्णिमाम्यां तिथौ अपना अपना नाम लिखिए। बुद्ध का नाम पता है? ऐसे बुद्धस्य श्रुति स्मृति पुराणोक्त फल प्राप्त्यर्थम अप्राप्त लक्ष्मी प्राप्त्यर्थम प्राप्त लक्ष्मी चिरकाल स्थिर भव सकल कामना संसिद्ध्यर्थम धर्म अर्थ काम मोक्ष तदुपरांत भगवद भक्ति प्रीत्यर्थम अहम अद्य दिनांक ब्राह्मण वैष्णव द्वारे श्री गौरनिताय अभिषेक अहम गुणजात। ब्रह्म संहिता की जय। ईश्वरः परमः कृष्ण सच्चिदानंद विग्रह अनादिरादिर्गोविंद सर्वकारण कारणम् चिन्तामणि प्रगर सद्मशुकल्पवृक्ष लक्षावृतेषु सुरभिरविपालयन्तम् लक्ष्मी सहस्रशतसम्भ्रमसेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि। वेणुं कुणन्दमरविन्ददलायदाक्षम् बर्हावदं समसिदाबुधसुन्दराङ्गम् कन्दर्पकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषं तमहं भजामि। आलोलचन्द्रकलसद्वनमाल्यवंशी रत्नाङ्गदं प्रणयकेलिकलाविलासम् श्यामं त्रिभङ्गललितं नियतप्रकाशम् गोविन्दमादिपुरुषं अहं भजामि। अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि। अद्वैतमच्युतमनादिमनन्दरूपम् आदिं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि। पन्दास्तु कोटिशतवत्सरसम्भ्रगम्यो वायोरदाभिमनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्र पदशीन्यविचिन्त्यतत्ते गोविन्दमादिपुरुषं तमहं भजामि। एकोऽप्यसौरजयितुं जगदण्डकोटि यच्चक्तिरस्ति जगदण्डचयायनन्दः अण्डान्तरस्य परमाणुचयान्तरस्थम् गोविन्दमादिपुरुषं तमहं भजामि। यद्भावभावितधियो मनुजास्तदैव सम्प्राप्य रूपमहिमा सनयानभूषा सूक्तैर्यमेव निगमः प्रतिदैः सुवन्ति गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मय सदुज्ज्वल विग्रहस्य आनन्दचिन्मय रसप्रतिभाविदाभिः ताभिरेव निजरूपदया कलाभिः
गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनच्छुरितभक्तिविलोचनेन सन्दासदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्यगुणस्वरूपम् गोविन्दमादिपुरुषं तमहं भजामि नामादिमूर्तिसुकलानि यमेन तिष्ठन् नानावतारमगरोधु भुवनेषु किन्दु कृष्णः स्वयं समभवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रतापभवतो कोटिस्य शेषवसुधादिविभूतिभिन्नम् तद्ब्रह्मनिष्कलमनन्तमशेषभूतम् गोविन्दमादिपुरुषं तमहं भजामि माया यस्य जगदण्डशराणि सूते त्रैगुण्यतद्विषयवेदविदायमाना सत्त्वावलम्बि परसत्त्वं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मतया मनस्सु यप्राणिनां प्रतिपदं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्यजस्रम् गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजदाम्नि तले च तस्य देवी महेश हरितामसुतेषु तेषु ते प्रभावनिचयामिराश्रयेण गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेव चायेव यस्य भुवनानि विभक्ति दुर्गा इच्छानुरूपमपि यस्य च चेषते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीणं यदा दधिगारविशेषयोगा सञ्जायते नैतत पृथगस्ति हेतो यशम्भुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीवातिरेव शान्तरमभ्युपेत्य दीवाय देवि वृतहेतुसमानधर्मा यस्तादृदेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यकारणानवजलेव जलिष्मयोगा विग्रामनन्दजगदण्डसरोमकूपा आधारशक्तिमवलम्ब्य परां स्वमूर्तिम् गोविन्दमादिपुरुषं तमहं भजामि यस्यैव निःश्वसितकालमतावलम्ब्य जीवन्विलोमविलजा जगदण्डनादा विष्णुर्महान् सहयस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि बाष्पान्यदात्मसकलेषु निजेषु तेजा स्वीयं कियत्प्रकटयत्यपि तद्वदत्रा ब्रह्मा एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भा वन्दे प्रणामसमये सगनाविराजा विघ्नान्विहन्तु मनमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं
तमहं भजामि अग्निर्मणि गगनमम्बुमरुद्दिशश्च कालस्तथात्ममनसीति जगत्त्रयाणि यस्माद्भवन्ति विशन्ति यं गोविन्दमादिपुरुषं तमहं भजामि यच्चतुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजः यस्याज्ञया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोतपापनिजयस्तुदयस्तवांसि ब्रह्मादिकीटपदगावदयश्च जीवा यद्दत्तमा प्रयुगतः प्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्तीन्द्रगोपमदवेन्द्रमहोत्सधर्मा बन्धानुरूपबलभाजनमातनोदि कर्माणि निर्दहति किन्तु च भक्तिभाजा गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजप्रणयादिभिः वात्सल्यमोहगुरुगौरवसेवामे सञ्जिन्यतस्य सदृशिं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रियः कान्तः परमपुरुषः कल्पतरो द्रुमा भूमि चिन्तामणिगणमयी सोऽयममुखं कदा गानं नाट्यं नमनमपि वंशी प्रियसरी निदानन्दं योगी पदं कलास्वादमपीच स यत्र सुरवीर्यस्य सुमः निमेषाकाख्यो वा वदति नयत्रादिसमया भजे सेदीपं तमाम्यह गोलोकनिधियं विनन्दस्ते सन्तः सच्चिदानन्दविग्रहम् अनादिर्गोविन्द सर्वकारणकारणम् हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे ब्रह्म संहिता की ऋषि गौरसाय अभिषेक महामहोत्सव की गौर प्रेमानंदे हरे कृष्णा हरे कृष्णा कृष्णा हरे हरे राम राम हरे धन्यवाद धन्यवाद आपका हरे कृष्णा कृष्णा हरे हरे राम हरे
Ram Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Hare Ram Ram Hare Krishna Hare Krishna Hare lahat. Hare Krishna Hare Krishna Hare Hare Ram Hare Ram Ram Hare Hare Krishna Hare Hare Ram Hare Ram Hare Krishna Hare Krishna Krishna Hare Hare Ram Hare Ram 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 Hare Hare Krishna Hare Krishna Krishna Hare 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 Ram Hare Ram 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Ram Hare Ram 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Ram Hare Ram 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Ram Hare Ram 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Ram Hare Ram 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Ram Hare Ram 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Ram Hare Ram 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Ram Hare Ram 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 Hare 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 Krishna Hare Krishna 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 Hare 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 Ram Hare Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare Hare
Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare Ram Hare Hare Krishna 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 Hare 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 Ram Hare
Gopal, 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 Jai Jai. Govinda, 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 Jai Jai. Gopal, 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 Jai Jai. Govinda Jai Jai Gopal Jai Jai. Radha Rani Govinda Jai Jai. Radha Ramana Hari Govinda Jai Jai. Radha Rani Govinda Jai Jai. Radhe Govinda Govinda Radhe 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 Govinda Govinda Radhe Govinda Radhe Gopal Radhe Govinda Radhe Gopal Radhe Govinda Radhe Gopal Govinda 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 Hari Hari Bol.